नमस्ते रुद्रमन्यवभूतोपनिषदे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या तैषुस्तिमतमाधिकम् बभूव तेदनुः शिवाशरव्याय तवतया नो रुद्रम् मृडया या ते रुद्रशिवा तनूरघोर अपापकाशिनी तया नस्तनुभाषन्तवया गिर्सन्ताभिजागशीः या विषम् गिच्छन्तः ते विभर्षस्तने शिवाम् गिरिप्रसम् गुरुमाहिकुम् त्रिवेन वचसा स्वाजिरिताच्छावदामसि यथा नः सर्वमिज्जन्त यक्ष्मम् सुमनाप्स् अभ्यवोचदति प्रस्मो दैव्योऽभिषक् अहीगुप्तधन्वाम् जम्बगिम् सन्वा आश्रयातु धान्यः असौ यस्राम्रो अरुणबुधमभ्युस्तु मङ्गलः ये क्षेमागुम् रुद्रा अभितो दिक्षु कृता सकस्रतो वै गुम्बीड ईमते असपतिनीलग्रीवो विलोपितः उदैनम् गोप अदुधन्नदुधन्नुदघार्यः उदैनम् विश्वाभूतानि सदुष्टो मुदयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय नीलुते ततोऽव्यो हस्ते तेभ्यो करम् नमः क्रमुञ्च तन्मनस्त्वमुयोदार्तियोर्ज्याम् यास्ते हस्तकित्पत्तभगवो वप सत्यतनुत्वगुम् सहस्रासु पदेषु ते निशीर्यशल्यानात्मकातिवो न सुमना भव विज्जम् ननुक्कपर्तिनो विशल्यो मानवागुम्भुना अनेकन्नस्ते च महापुरस्य निशङ्करिः या ते हेतिर्मीडुष्टमहस्ते बभूव तेदनुः तयास्मान् विश्वहस्त्वमयक्ष्वया परिभुजाम् नमस्ते अश्वायुधाय कातताप्तुक्तमे उमाभ्यामुदते नमो बाहुभ्याम् प्रमदन्वने फलिते जन्मनो नेति रस्मान् वृणक्तु विश्वतः अथो विसुदिस्तवारे तस्मिन्निदेहितम् नमस्ते रुद्रमन्यवभूतोपनिषदे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या तैषुस्तिमतमाधिकम् बभूव तेदनुः शिवाशरव्याय तवतया नो रुद्रम् मृडया या ते रुद्रशिवा तनूरघोर अपापकाशिनी तया नस्तनुभाषन्तवया गिर्सन्ताभिजागशीः या विषम् गिच्छन्तः ते विभर्षस्तने शिवाम् गिरिप्रसम् गुरुमाहिकुम् त्रिवेन वचसा स्वाजिरिताच्छावदामसि यथा नः सर्वमिज्जन्त यक्ष्मम् सुमनाप्स् अभ्यवोचदति प्रस्मो दैव्योऽभिषक् अहीगुप्तधन्वाम् जम्बगिम् सन्वा आश्रयातु धान्यः असौ यस्राम्रो अरुणबुधमभ्युस्तु मङ्गलः ये क्षेमागुम् रुद्रा अभितो दिक्षु कृता सकस्रतो वै गुम्बीड ईमते असपतिनीलग्रीवो विलोपितः उदैनम् गोप अदुधन्नदुधन्नुदघार्यः उदैनम् विश्वाभूतानि सदुष्टो मुदयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय नीलुते ततोऽव्यो हस्ते तेभ्यो करम् नमः क्रमुञ्च तन्मनस्त्वमुयोदार्तियोर्ज्याम् यास्ते हस्तकित्पत्तभगवो वप सत्यतनुत्वगुम् सहस्रासु पदेषु ते निशीर्यशल्यानात्मकातिवो न सुमना भव विज्जम् ननुक्कपर्तिनो विशल्यो मानवागुम्भुना अनेकन्नस्ते च महापुरस्य निशङ्करिः या ते हेतिर्मीडुष्टमहस्ते बभूव तेदनुः तयास्मान् विश्वहस्त्वमयक्ष्वया परिभुजाम् नमस्ते अश्वायुधाय कातताप्तुक्तमे उमाभ्यामुदते नमो बाहुभ्याम् प्रमदन्वने फलिते जन्मनो नेति रस्मान् वृणक्तु विश्वतः अथो विसुदिस्तवारे तस्मिन्निदेहितम्